नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। माया कल्पित मातृता मुख मृषाद्वैत प्रपंचाश्रय सत्य ज्ञान सुखात्मक श्रुति शिखोत्थाखंडधी गोचरः मिथ्या बंध विधूननेन परमानंदैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णु विकल्पोज्झितः। अंशित्व हेतुकम् अनुमानं निरूप्यमानमस्ति। तत्र समन्वयः कृतः, सिद्धसाधनम् अर्थान्तरं च परिहृतम्। इतः परम् अन्ये हेत्वाभासाः तस्यैव अनुमानस्य उपरि उद्भाव्यन्ते परिह्रियन्ते च। बाधः उद्भाव्यते, विरोधः उद्भाव्यते, व्यभिचारः उद्भाव्यते, सत्प्रतिपक्षः उद्भाव्यते, उपाधिश्च उद्भाव्यते। एते सर्वेपि हेत्वाभासाः चिन्तिताः। तत्र आदौ बाधः। अयं पटः एतत्तन्तुनिष्ठ अत्यन्ताभावप्रतियोगी इति साध्यते। अस्मिन् पटे एतत्तन्तु निष्ठत्वमेव अस्ति, न तु एतत्तन्तुनिष्ठ अत्यन्ताभावप्रतियोगित्वम् इति। इह तन्तुषु पटः इत्यादि प्रत्यक्षेण बाधो भवति। अयं पटः एतत्तन्तुषु अस्ति इत्येतत् ग्राहकं प्रमाणं यद्यदस्ति तैः प्रमाणैः बाधः साध्याभावो निश्चितः इति कृत्वा बाधो भवति किल इति चेत् न च प्रकृतेऽपि बाधः तस्य उद्धरिष्यमाणत्वात्। यद्यपि अत्र विशिष्य समाधानं नोक्तम्, यतोहि विशिष्य बाधवारणाय अनेकानि प्रकरणानि अग्रे वर्तन्ते। प्रत्यक्षबाधः, तत्रापि ऐन्द्रियकप्रत्यक्षबाधः, साक्षिप्रत्यक्षबाधः, अनुमानबाधः, आगमबाधः, अनेकविधाः बाधाः चिन्तिताः परिहृताश्च। आगमबाधोद्धारप्रकरणम् इति एकं प्रकरणमस्ति। तावत्पर्यन्तं बाधवारणमेव। इत्युक्ते इदं प्रकरणं समाप्य अनन्तरं सोपाधिगत्वभङ्गः इति एकं प्रकरणं, तदपि समाप्य बाधवारणमार्थमेव सर्वोऽपि विचारः इति कृत्वा तत्रैव वक्ष्यते। अतः बाधविषये इदानीं किमपि नोक्तं। किञ्चिदेकं वक्तव्यं चेत्, सामान्यतः वक्तव्यं चेत् किं वक्तव्यं, प्रत्यक्षविरोधः इति उच्यते खलु। अस्मिन् पटे एतत्तन्तुनिष्ठ अत्यन्ताभावप्रतियोगित्वं यदि साध्यते, इत्युक्ते अयं पटः एतत्तन्तुष्वेव नास्ति इति साध्यते चेत् अयं पटः एतत्तन्तुषु अस्ति इत्येतत् ग्राहकपटः सन् इत्येतत् पटे सत्त्वग्राहकप्रत्यक्षेण विरोध इति वक्तव्यम्। तत्र सिद्धान्ती किं वदेत्, प्रत्यक्षेण बाधो न भवति, यतोहि प्रत्यक्षेण मिथ्यात्वानुमान विरोधि सत्वं ग्रहीतुं न शक्यते। मिथ्यात्वानुमान विरोधि सत्वं ग्रहीतुं न शक्यते इति उक्त्वा वारणं कर्तव्यम्। कालत्रय कालानवच्छिन्न अत्यन्ताभाव प्रतियोगित्वं साध्यते। कालानवच्छिन्न अत्यन्ताभाव प्रतियोगित्वं यदा साध्यते तदा
वर्तमानकालमात्रग्राहि प्रत्यक्षेण बाधो न उद्भावयितुं शक्यते इति एकम्। अपि च किं तत् सत्वम् इति वक्तव्यं। प्रत्यक्षेण गृह्यमाणं किं सत्वं? कालत्रय अबाध्यत्वं सत्वं। यदि प्रत्यक्षेण गृह्येत तर्हि अवश्यं बाधः स्यात्। कालत्रय अबाध्यः पटः इत्येवं चक्षुषा गृहीतुं शक्यते चेत् अस्य अनुमानस्य मिथ्यात्वानुमानस्य बाधो भवति। परन्तु तथा ग्रहीतुं प्रत्यक्षेण न शक्यते। प्रत्यक्षस्य इन्द्रियस्य वर्तमानकालमात्रग्राहित्वात् कालत्रयविषये किमपि ग्रहीतुम् अशक्यत्वात् कालत्रय अबाध्यत्वस्य प्रत्यक्षेण ग्रहणासम्भवात् इति एका कोटिः। एतदुपरि इतोपि प्रष्टव्यं। तत्सर्वं प्रश्नोत्तरादिकं तत्रैव अस्ति। अपि च प्रत्यक्षेण गृह्यमाणं सत्वं किं? कालत्रयाबाध्यत्वं न इत्युक्ते अन्यत् किं तर्हि? सत्ताजातिरूपं। किं तत् सत्ताजातिरूपम्? अद्वैतिनाम् अभिमता सत्ताजातिश्चेत् ब्रह्मस्वरूपभूतं सत्वमेव। तद् घटादौ नास्ति, आरोपितत्वसम्बन्धेनैव अस्ति। ब्रह्मस्वरूपभूतं सत्वम् आरोपितत्वसम्बन्धेन घटे अस्ति इति कृत्वा घटस्य मिथ्यात्वसाधने अत्यन्ताभावप्रतियोगित्वसाधने कोऽपि क्लेशो नास्ति। यदि नैयायिकाभिमता सत्ताजातिः चक्षुरिन्द्रियग्राह्या तत् पटादौ अपि गृह्यते, तस्मात् बाधो भवति इत्युच्यते, तदपि न भवति। यतः तदपि सापि सत्ताजातिः अत्यन्ताभावप्रतियोगित्वविरोधिनी नास्ति इति सर्वम् एतत् सर्वं विस्तरेण विचार्यते, समर्थयिष्यते, तत्रैव पश्यामः। अतः तस्य उद्धरिष्यमाणत्वात् इति विलिख्य अग्रे गतम्। उद्धरिष्यमाणत्वं नाम निराकरिष्यमाणत्वम् इत्यर्थः। तदुपरि प्रश्नः, न च अत्यन्ताभावस्य प्रामाणिकत्व अप्रामाणिकत्व विकल्पावकाशः तस्य प्रागेव निरस्तत्वात् इति। अनेन अनुमानेन उपादाननिष्ठ अत्यन्ताभाव प्रतियोगित्वरूपं मिथ्यात्वं यदा सिद्ध्यति कार्यपदार्थानां, तत्र मिथ्यात्वस्वरूपघटकः यः अत्यन्ताभावः सः प्रामाणिको वा अप्रामाणिको वा इति न्यायामृतकारेण प्रश्नः क्रियते। एतत् सर्वं प्रागेव निरस्तम् इत्येव समाधानम् उक्तं। कथं प्रागेव निरस्तम् इत्युक्ते प्रामाणिकं वा अप्रामाणिकं वा इति प्रश्नः। प्रामाणिकं वा अप्रामाणिकं वा इति प्रश्नस्य कः आशयः? यदि पारमार्थिको वा व्यावहारिको वा इति प्रश्नस्य आशयः। यतः प्रामाणिकं चेत् पारमार्थिकं भवेत् इति मत्वा प्रामाणिकम् इत्युक्ते पारमार्थिकम्, अन्यत् सर्वम् अप्रामाणिकम् इति मत्वा अयं विकल्पः कृतश्चेत् तत्रैव पर्यवसानं। पारमार्थिको वा व्यावहारिको वा प्रातिभासिको वा इति अयं विचारस्तु प्रागेव कृतः। कथं अस्य प्रश्नस्य समाधानं कथं वक्तव्यम् इति तु चिन्तितं, तस्मात् पुनः नोच्यते। वस्तुतस्तु प्रामाणिकत्वम् इत्यस्य कोऽर्थः? प्रामाणिकम् इत्युक्ते प्रमाणेन सिद्धम् इत्यर्थः। तत् पारमार्थिकमेव भवेत् इति नास्ति। यतः प्रामाणिकत्वं प्रकारान्तरेणापि चिन्त्यते। व्यवहारकाल अबाध्यत्वरूपमपि प्रामाणिकत्वं भवति। घटपटादीनां प्रामाणिकत्वं नाम किं? प्रमाविषयत्वं। तत्र व्यवहारकालीन अबाध्यत्वमात्रं तत्र प्रमालक्षणे प्रवेशितम् इति कृत्वा व्यवहारकालीन अबाध्यपदार्थग्राहकस्यापि प्रमाणस्य प्रमाणत्वं, तेन गृहीतस्य पदार्थस्य प्रामाणिकत्वं। प्रामाणिकत्वं नाम प्रमाणेन गृहीतत्वं। तर्हि व्यावहारिकपदार्थानां सर्वेषामपि प्रामाणिकत्वमस्ति। एवं च अयम् अत्यन्ताभावः प्रामाणिकः इति कथने अस्माकं कोऽपि क्लेशो नास्ति। प्रामाणिकत्वाय पारमार्थिकत्वम् अपेक्षते इति नास्ति इति। व्यावहारिकं चेत् बाध्यते खलु इति भवता प्रष्टव्यं। तदा अस्माभिः वक्तव्यं प्रामाणिकत्वलक्षणे कालत्रयाबाध्यत्वं न प्रवेशितं, किन्तु व्यवहारकालीन अबाध्यत्वमेव तत्तु अस्ति चेत् प्रामाणिकम् इति वक्तुं शक्यते इति समाधातव्यं। नो चेत् तत्र
पारमार्थिको वा व्यावहारिको वा इत्यभिप्रायश्चेत् तत्र द्वितीयमिथ्यात्वलक्षणनिरूपणकाले यथा उक्तं तथा समाधातव्यम् इति अभिप्रेत्य उक्तं तस्य प्रागेव निरस्तत्वात् इति। इतः परं न च कस्यचित् पटस्य संयोगवृत्त्या एतत्तन्तुषु सत्त्वेन तत्र व्यभिचार इति वाच्यम्। इदं किम् इत्युक्ते एतत्तन्तु निष्ठ अत्यन्ताभाव प्रतियोगित्वम् एतत्तन्तु समवेते पटे साध्यते अस्माभिः। एतत् तन्तु समवेतस्य पटस्य एतत्तन्तु निष्ठ अत्यन्ताभाव प्रतियोगित्वं साध्यते। तर्हि एतत्तन्तु संयुक्तः कश्चन पटो भवति खलु, सम्भवेत् एतत्तन्तुषु समवेतः अयं पटः अस्ति, तत्र संयुक्तोऽपि कश्चन अन्यः पटः अस्य पटस्य उपरि यदि स्थाप्यते तर्हि तस्य पटस्य एतत्तन्तु संयोगो लभ्यते। भवदीय अनुमानेन किं क्रियते, एतत्तन्तु समवेतस्य पटस्य अत्यन्ताभाव प्रतियोगित्वं साध्यते। तर्हि एतादृश अत्यन्ताभाव प्रतियोगित्वम् एतत्तन्तु संयुक्ते पटे नास्ति। उपादाननिष्ठ अत्यन्ताभाव प्रतियोगित्वम् उपादेये खलु इदानीं साध्यते। तर्हि एतत्तन्तु संयुक्ते पटे इदं साध्यं नास्ति इति मत्वा पृच्छति, एतत् साध्याभाववति एतत्तन्तु संयुक्ते पटे अंशित्वरूपहेतोः सत्त्वात् व्यभिचारः इति प्रष्टुराशयः। तत्र उच्यते तत् समवेतस्य तन्निष्ठात्यन्ताभाव प्रतियोगित्वम् अङ्गीकुर्वतः तत् संयोगिनः तन्निष्ठा अत्यन्ताभाव प्रतियोगित्वाङ्गीकारेण पक्षसमत्वादिति कैमुतिकन्यायः इति उच्यते खलु। समवेतस्यैव यः अत्यन्ताभावं साधयितुमिच्छति तस्य संयुक्ते पटे अत्यन्ताभावं साधयितुं को वा क्लेशः। समवेत एव पटः तत्र नास्ति इति यः वक्तुम् आगतः तस्य तु संयुक्ते पटे का वा करुणा भवति, सोऽपि नास्त्येव इत्येव साधयिष्यति इति उच्यते। परन्तु प्रश्नस्तु तिष्ठति, यदा भवतः साध्यं कथं निर्दिश्यते इत्यनुसारेण खलु। साधयतु संयुक्तेपि अत्यन्ताभाव प्रतियोगित्वं साधयतु, समवेतेपि साधयतु, यत्र कुत्रापि साधयतु, साध्यनिर्देशानुसारेण मम प्रश्नः इति सः वदेत्। तदा उच्यते पक्षसमत्वं। समवेते पटे अयं पटः इति पक्षः, सः एतत्तन्तु समवेतः एव प्रकृते निर्दिष्टः यद्यपि, परन्तु संयुक्तोऽपि तत्र पक्षसमः पक्षसमत्वम् इति उक्तं खलु। साध्यनिर्देशशून्यत्वे सति पक्षतावच्छेदकवत्वं पक्षतावच्छेदकाक्रान्तत्वं पक्षसमत्वं। यद्यपि संयुक्तपटः अत्र न निर्दिष्टः अस्मिन् प्रयोगे, परन्तु सोऽपि पक्षतावच्छेदकविशिष्ट एव। पक्षतावच्छेदकं तदेव आरम्भे यदुक्तं तदेव पक्षतावच्छेदकम्। अयं पटः इत्युक्ते किं, प्रातिभासिकपटः पक्षीक्रियते वा? नास्ति खलु। ब्रह्मप्रमा अतिरिक्त अबाध्यः पट एव पक्षीक्रियते। तत्र सः पटः समवेतपटः इति न संयुक्तपटोऽपि भवतु इति पक्षसमत्वमस्ति। एवञ्च पक्षे पक्षसमे च न व्यभिचारः इति द्विधिकारैः उक्तं। यथा पक्षे न व्यभिचारः प्रष्टव्यः, एवं पक्षसमेपि व्यभिचारो न प्रष्टव्यः इति कृत्वा अत्र व्यभिचारदोषो नास्ति। तदेव उक्तं तत् समवेतस्य तन्निष्ठात्यन्ताभाव प्रतियोगित्वम् अङ्गीकुर्वतः मम अद्वैतिनः तत् संयोगिनः तन्निष्ठात्यन्ताभाव प्रतियोगित्वाङ्गीकारेण अवश्याङ्गीकारेण इत्यर्थः। पक्षसमत्वं तत्रापि साध्यते एव इति। न च अव्याप्यवृत्तित्वेन अर्थान्तरम्। यदि संयोगी पटोपि अत्यन्ताभाव प्रतियोगी इति साध्यते, एतत्तन्तु संयुक्तः पटः एतत्तन्तु निष्ठा अत्यन्ताभाव प्रतियोगी इति साध्यते चेत् सिद्धसाधनं वा अर्थान्तरं वा भवति। यतः संयोगस्य अव्याप्यवृत्तित्वं सर्वसम्मतं। संयोगस्य अव्याप्यवृत्तित्वं परस्य इष्टमस्ति। तर्हि एतत्तन्तु संयुक्तः पटः एतत्तन्तुषु नास्ति इत्युक्ते नूतनं किमपि न। यदवच्छेदेन तस्य एतस्य पटस्य संयोगः तदन्यावच्छेदेन तस्मिन् तन्तौ सः पटौ नास्ति इति
अव्याप्यवृत्तित्वमादाय अर्थान्तरं सिद्धसाधनं वा भवति इति चेत् तत्र उच्यते पट तदभावयोः एकाधिकरणवृत्तौ विरोधस्य जगति दत्तजलाञ्जलित्वप्रसङ्गात् संयोगतदभावयोः अपि एकाधिकरणवृत्तित्वानभ्युपगमात् इति परमं समाधानम् उक्तम्। अव्याप्यवृत्तिपदार्थ एव मया प्रथमतः खण्ड्यते अनन्तरमेव इदम् अनुमानं प्रयुज्यते इति। अव्याप्यवृत्तिपदार्थः कुतः खण्ड्यते इत्युक्ते अव्याप्यवृत्तित्वं नाम किं स्वाधिकरणवृत्ति अत्यन्ताभाव प्रतियोगित्वम् इति। स्वाधिकरणे स्वस्य अत्यन्ताभावोऽपि अस्ति इति यदि स्थितिः तर्हि अव्याप्यवृत्तिः इति उच्यते। तत् प्रागेव उक्तम्। अव्याप्यवृत्तित्वं कस्यापि न वक्तव्यं। यदि उच्येत तर्हि विरोधः नाम कः स्यात् लोके। भावाभावयोरपि सामानाधिकरण्यं प्रामाणिकं यदि इष्यते, प्रामाणिकं सामानाधिकरण्यं यदि इष्यते इत्युक्ते समसत्ताकं सामानाधिकरण्यम् इष्यते तर्हि विरोध एव न स्यात्। मिथ्यात्वानुमाने तु सामानाधिकरण्यम् अस्ति परन्तु विरोधो भवतु इति कृत्वैव तत्र विरुद्धमेव अपेक्षते। नाम सामानाधिकरण्यं सह्यते। एकस्य सत्ताम् अधिकसत्ताम् अपहर्तुं खलु मिथ्यात्वानुमानं प्रयुज्यते। तत्र चिन्ता नास्ति। अन्याभिप्रायेण यदा सामान्यतः भावाभावयोः एकाधिकरणवृत्तित्वम् इति तु न वक्तव्यं तर्हि लोके विरोधः इत्येव निरूपयितुं न शक्यते इति आपतेत्। अतः भावाभावयोः एकाधिकरणवृत्तित्वं नाङ्गीक्रियते, अव्याप्यवृत्तिपदार्थ एव नाङ्गीक्रियते इति एकं समाधानं। पङ्क्ति कथमस्ति? पट तदभावयोः एकाधिकरणवृत्तौ विरोधस्य जगति दत्तजलाञ्जलित्वप्रसङ्गात्। तत् किं दत्तजलाञ्जलित्वं? जलाञ्जलिः, जलम् अयमेव जलाञ्जलिः इत्युक्ते सः निष्कासितः इत्यर्थः। एवं रूपे शैलीविशेषः। दत्तजलाञ्जलित्वम् इत्युक्ते दत्ततिलाञ्जलिः इत्यपि प्रयोगः अस्ति। दत्ततिलाञ्जलिः, तिलाञ्जलिः कदा दीयते? ऊर्ध्वकर्मणि, और्ध्वदेहिके कर्मणि तिलाञ्जलिः दीयते। समाप्तम् इत्यर्थः। तस्य इतः परं सम्बन्धो नास्ति इत्यर्थः। एवं दत्तजलाञ्जलिः इत्यपि प्रयोगः। तर्हि इत्युक्ते दत्तजलाञ्जलित्वप्रसङ्गात् इत्युक्ते विरोध इत्येव नास्ति इति। विरोधः इति पदार्थ एव नास्ति इति उक्तं स्यात्। एवं तु न भवेत्। अतः संयोग तदभावयोः एकाधिकरणवृत्तित्वं नाभ्युपगम्यते। किं तर्हि अधिकरणम् इत्युक्ते यदेव अवच्छेदकम् इत्युच्यते तदेव अधिकरणम् इति वदामः। अग्रावच्छेदेन कपिसंयोगः अस्ति इत्युक्ते अग्रमेव अधिकरणम्। अग्रावच्छेदेन वृक्षः अधिकरणम् इति मास्तु। अग्रावच्छेदेन वृक्षः अधिकरणम् इत्युक्ते अधिकरणं वृक्षः, तत्रैव अन्यावच्छेदेन तस्य अत्यन्ताभावो वर्तते इति वक्तव्यम् आपतेत्। तथा मास्तु, अग्रमेव अधिकरणम् इति अस्तु इति पूर्वमेव द्वितीयमिथ्यात्वलक्षणप्रसङ्गे इदं निरूपितम्। अभ्युपगमेव इति अग्रे। अभ्युपगमेव अव्याप्यवृत्तिपदार्थस्य अभ्युपगमः क्रियते इति पक्षे वस्तुगत्या मया न क्रियते इति समाधानं, मुख्यं समाधानम् उक्तम्। इदानीम् अभ्युपगमेव यदि अभ्युपगम्यते, परमतरीत्या अभ्युपगम्यते चेत् किं कर्तव्यम्? अव्याप्यवृत्तित्वं वारयितुं किञ्चित् निवेशनीयम्। कथं निवेशनीयम्? एतत् तन्तुत्वावच्छिन्नवृत्तित्वम् अत्यन्ताभावस्य विशेषणं देयम्, तावदेव। साध्यं किमस्ति? एतत् तन्तुनिष्ठ अत्यन्ताभावप्रतियोगित्वम्। तत्र एतत् तन्तुनिष्ठत्वम् अत्यन्ताभावे विशेषणमासीत्। एतत् तन्तुनिष्ठत्वम् इत्यस्य स्थाने एतत् तन्तुत्वावच्छिन्नवृत्तित्वम्। एतत् तन्तुत्वावच्छिन्नवृत्तिः यः अत्यन्ताभावः, एतत् तन्तुत्वावच्छेदेन वर्तते, तस्य तादृश अत्यन्ताभावप्रतियोगित्वं पटे साध्यते। एवञ्च एतत् तन्तुत्वावच्छेदेन विद्यमानस्य पटस्य एतत् तन्तुत्वावच्छेदेनैव अत्यन्ताभावः साध्यते। इदानीम् अन्यावच्छेदेन तस्य अत्यन्ताभावः सिद्धः इति वक्तुं न शक्यते। यदवच्छेदेन सः अस्ति तदवच्छेदेनैव अत्यन्ताभावः साधितो भवति इति कृत्वा
अन्यावच्छेदेन अस्तु इति प्रष्टुं त्वया न शक्यते इत्यर्थः। अभ्युपगमेव एतत् तन्तुत्वावच्छिन्नवृत्तित्वम् अत्यन्ताभावस्य विशेषणं देयम्। एवम् एतत् कालीनत्वमपि एतत्कालीनः अत्यन्ताभावः तत्प्रतियोगित्वम् इति वक्तव्यम्। अन्यथा अन्यकालावच्छेदेन अत्यन्ताभावसिद्धः इति कालिकाव्याप्यवृत्तित्वं दैशिकाव्याप्यवृत्तित्वम् इति द्वेधा। एवञ्च कालिकाव्याप्यवृत्तित्वमादायापि अर्थान्तरं मा भूत् इत्येतदर्थम् एतत् कालीनत्वमपि अत्यन्ताभावे विशेषणं देयम्। एतत् कालो नाम एतत् पटकालः इत्यर्थः। एतत् पक्षीभूतपटकालवृत्ति अत्यन्ताभावप्रतियोगित्वं पटे सिद्ध्यति चेत् तत् मिथ्यात्वं विना निरूपयितुं न शक्यते। तेन कालान्तरीयाभावमादाय न अर्थान्तरम्। इतः परं पुनः प्रत्यक्षबाधः प्रकारान्तरेण न च इह तन्तुषु पटः इति प्रत्यक्षबाधः। पूर्वं सामान्यतः बाधः पृष्टः, इदानीं विशिष्य प्रत्यक्षबाधः पृच्छ्यते। न च इह तन्तुषु पटः इति प्रत्यक्षबाधः। एवं प्रतीतिरस्ति खलु, इह तन्तुषु पटः इति प्रतीतिरस्ति, अस्ति वा? अस्ति वा इत्युक्ते वैशेषिकवासनावताम् अस्ति, लोकसाधारणी प्रतीतिः इति एवं नास्ति। इह तन्तुषु पटः इति नास्ति, पटे तन्तवः इत्येव लोके प्रतीतिः। एवञ्च सार्वजनीनप्रतीतिः इति नास्ति, परीक्षकाणां प्रतीतिः इति कथञ्चित् वक्तव्यं। प्रत्यक्षप्रतीतिः अस्ति इति प्रश्नः। न च इह तन्तुषु पटः इति प्रत्यक्षबाधा तस्य भ्रमसाधारणतया चन्द्रप्रादेशिकत्वप्रत्यक्षवत् अप्रामाण्यशङ्कास्कन्दितत्वेन अबाधकत्वात् इति एकं समाधानम् अत्र उक्तं। प्रत्यक्षबाधस्थले इदम् एकं समाधानं। प्रत्यक्षं किञ्चित् अन्यथा विषयं ग्राहयति, भवता तु मिथ्यात्वं यदि साध्यते तर्हि प्रत्यक्षेण विरोधो भवति इति उच्यते। तदानीं समाधानं दीयते, प्रत्यक्षप्रतीतिः या अस्ति सा विश्वसनीया न वा इति एतावता अस्माभिः न निर्णीतं। यतोहि प्रत्यक्षं बहुत्र अन्यथापि ग्राहयति, अन्यथापि ग्राहयति प्रत्यक्षं। चन्द्रप्रादेशिकत्वप्रत्यक्षमस्ति। चन्द्रः प्रादेशिकः, प्रादेशिकः इत्यस्य परिच्छिन्नपरिमाणवान् इत्यर्थः, अत्यन्तस्वल्पपरिच्छिन्नः इति। इतः स्वल्पपरिमाणः चन्द्रः दृश्यते, तावदेव चन्द्रबिम्बमस्ति इति सत्यं वा? तथा नास्ति, तत् ज्योतिषशास्त्रेण विरुद्धं। चन्द्रस्य परिमाणं महत्परिमाणमस्ति इति तु ज्योतिषशास्त्रेण उच्यते, परन्तु प्रत्यक्षं तथैव ग्राहयति इति कृत्वा प्रत्यक्षेण गृहीतम् इत्येतावन्मात्रेण तत् तथैव इति निश्चेतुं न शक्यते। तत्र दोषाः अनेके सम्भाव्यन्ते, प्रत्यक्षस्य दोषाः अनेके भवन्ति। अतः प्रत्यक्षेण इह तन्तुषु पटः इति गृहीतम् इत्येतावता इह तन्तुषु पटो नास्ति इति मिथ्यात्वानुमानं न प्रवर्तते इति नास्ति। इदं श्रुतिमूलकम् अनुमानं क्रियते, तस्मात् अनुमानं प्रबलं भवति इति समाधानं विवक्षितमस्ति। युष्माभिः प्रष्टुं शक्यते, प्रत्यक्षम् अन्यथा विषयं ग्राहयति इति उच्यते। श्रुतिरपि कदाचित् अन्यथा अन्यथा अर्थं प्रत्ययं जनयति खलु। एका एव श्रुतिः अद्वैतिनां कृते एकम् अर्थं बोधयति, द्वैतिनां कृते अन्यम् अर्थं बोधयति इत्येवं श्रुतेरपि इदं तुल्यं। श्रुत्या गृहीतम् इति कृत्वा तत्सर्वं सम्यक् इति वक्तुं न शक्यते, यतोहि श्रुत्या तात्पर्यभ्रमवतः श्रुत्या अन्यथा ग्रहो भवति। इदानीं परपक्षे ये वर्तन्ते तेषां प्रतीयमानः यः श्रुत्यर्थः सः सम्यक् नास्ति इत्येव खलु अस्माभिः वक्तव्यं। परन्तु सः वदेत् श्रुत्या गृहीतं, तस्मात् श्रुतिस्तु अन्यथा न वदति। सत्यं, श्रुतिः अन्यथा न वदति, परन्तु भवता अन्यथा गृह्यते खलु, भवता अन्यथा गृह्यते इति सः वदेत्। एवं स्थितिरस्ति। तत्र केन अन्यथा गृह्यते इति कथं निश्चेतुं शक्यते इति चिन्ता कर्तव्या।
तत्र किं नियामकम् इत्युक्ते तात्पर्यलिङ्गानि नियामकानि इति। तत्र तात्पर्यलिङ्गैः नियमनं भवति वा इत्युक्ते अवश्यं भवति। तत्र परीक्षा कर्तव्या। यः तात्पर्यलिङ्गानि सम्यक् साम्प्रदायिकीं पद्धतिम् अनुसृत्य तत्र योजयति तस्य तेन उक्तः अर्थः ग्राह्यः इति भवति। अस्तु, इदानीं श्रुतिः अन्यथा ग्राहयति कदाचित् इति अस्ति खलु, तद्वदेव प्रत्यक्षमपि। को विशेषः इत्युक्ते तथा न। महदेकं वैलक्षण्यमस्ति। श्रुतेस्तु यः कोऽपि अर्थः इति न, अन्ये अन्ये अर्थाः श्रुतिवाक्यात् प्रतीयेरन्, परन्तु कियत्पर्यन्तं? तात्पर्यनिश्चयपर्यन्तं। तात्पर्यसन्देहे सति अयमर्थो वा अन्यः अर्थो वा इत्यादि सन्देहाः भवन्ति। यदा तावत् तात्पर्यनिश्चयो भवति तात्पर्यलिङ्गैः, ततः परं यस्मिन् अर्थे तात्पर्यं निर्णीतं तमेव अर्थं प्रकाशयति श्रुतिः। इति श्रुतेर्वाक्यस्य विशेषो वर्तते। प्रत्यक्षस्य तथा न। मानान्तरेण ज्ञातं चन्द्रः महापरिमाणः इति, तथापि चक्षुः सम्यगेव निष्पीड्य दृश्यते चेदपि तथैव दृश्यते। महता यत्नेन दृश्यते चेदपि तत्र तत्त्वं ज्ञातं चेदपि चक्षुषा तथैव दृश्यते इति, एवं स्थितिरस्ति। अस्य कोऽर्थः? इन्द्रियस्य केचन नियताः दोषाः वर्तन्ते, दूरत्वादयो दोषाः। ते दोषाः नियताः, ते दोषाः वारयितुमेव न शक्यन्ते। दूरात् दृश्यते चेत् पदार्थः अल्पपरिमाण एव दृश्यते, सम्यक् न दृश्यते इति। एवञ्च एते केचन दोषाः प्रत्यक्षस्य नियताः, ते वारयितुमेव न शक्याः। श्रुतेस्तु तथा न। तात्पर्यसंशयभ्रमादिकं खलु दोषः, सः वारयितुं शक्यते। तात्पर्यनिश्चये जाते ततः परम् अन्यः अर्थः इति न। तस्मात् प्रत्यक्षस्य वारयितुम् अशक्याः अनेके दोषाः सम्भाव्यन्ते इति स्थिते इदं जगति अस्मिन् जगति सत्त्वग्राहि प्रत्यक्षं, घटस्सन् पटस्सन् इत्यादि प्रत्यक्षं यदस्ति तत्र कश्चिदपि दोषो नास्ति इति कथं भवता निर्णेतुं शक्यते? अकस्मात् यदा श्रुतिः तद्विरुद्धं श्रावयति, नेह नानास्ति किञ्चन इति यदा तात्पर्यवती श्रुतिः जगन्मिथ्यात्वं श्रावयति, तदा अस्मदीयप्रत्यक्षे तावत् विश्वासः कथं कर्तुं शक्यते इति सर्वैरालोचनीयं। कश्चित् दोषः नास्ति इति कथं स्यात्? सम्भाव्यते। एवञ्च सम्भाव्यमानदोषं प्रत्यक्षम् इति कृत्वा प्रत्यक्षबाधस्य महत् बलं नास्ति। अतः अनुमानेन इदानीं साध्यं साधयितुं शक्यते इति। एतद्विषये विस्तरस्तु अग्रे वर्तते एव। वस्तुगत्या सर्वमेतत् सुनिष्कर्षं विचार्यते चेदेव मिथ्यात्वानुमानस्य प्रयोगस्तु कार्यकरो भवति। अन्यथा केवलम् एवं साध्यं हेतुः एतत् सर्वं निर्देष्टुं शक्यते तावदेव। न च इह तन्तुषु पट इति प्रत्यक्षबाधः तस्य साधारणतया चन्द्रप्रादेशिकत्वप्रत्यक्षवत् अप्रामाण्यशङ्कास्कन्दितत्वेन अबाधकत्वात् बाधकत्वं नास्ति। यत् संदिग्धप्रामाण्यकं जातं, संदिग्धप्रामाण्यकं तु न बाधकं। यस्य प्रामाण्यं संदिग्धं तन्न बाधकं, निश्चितप्रामाण्यकस्यैव बाधकत्वात्। अनन्तरं विरोधः पृच्छ्यते। विरुद्धो हेतुः न च अन्यासमवेतस्य अंशित्वम् एतत्तन्तु समवेतत्वं विना न युक्तम् इति विरुद्धो हेतुरिति वाच्यम्। विरुद्धो हेतुः कथम् इत्युक्ते, भवता एतत् अंशित्वम् इति हेतु प्रयुज्यते। अंशित्वं नाम अंशारब्धत्वम्, अंशित्वम्, एवं खलु। तत् अंशो नाम अवयवः। अयं हेतुः तत्र पटस्य एतत्तन्तु समवेतत्वं खलु साधयिष्यति, न तु एतत्तन्तुनिष्ठा अत्यन्ताभावप्रतियोगित्वं। भवता एतत्तन्तुनिष्ठा अत्यन्ताभावप्रतियोगी इति साध्यं निर्दिश्य एतत्तन्तु समवेतत्वात् इति हेतुः प्रयुज्यते। एतत्तन्तु समवेत अंशित्वादिति।
अंशित्वात् इत्येव अस्तु अंशित्वम् अंशित्वम् एतत् तन्तु समवेतत्वं विना अनुपपन्नम् अंशित्वम् अस्ति चेत् कुत्रचित् समवेतं भवेत् खलु तद् तस्मात् अंशित्वम् एतत् तन्तु समवेतत्वं विना अनुपपन्नमिति कृत्वा अंशित्वरूपो हेतुः किं साधयेत् एतत् तन्तु समवेतत्वमेव साधयेत् न तु एतत् तन्तुनिष्ठा अत्यन्ताभाव प्रतियोगित्वम् एतस्मिन् तन्तुषु नास्ति इति न एतस्मिन् तन्तुषु समवायेन अस्ति इत्येव साधयिष्यति अयं हेतुः तस्मात् विरुद्धो हेतुः इति वाच्यम् इति तत्र वस्तुगत्या इदं युष्माभिः प्रष्टव्यम् अयं कीदृशः विरोधः विरुद्धो हेतुः इति कथं लक्षणसमन्वयः विरोधस्य विरोधः इत्युक्ते अत्यन्ताभाव साध्याभावसाधको हेतुः विरोधः इति वक्तव्यम् अत्र साध्यं वर्तते सिद्ध अद्वैतिनां साध्यमस्ति एतत् तन्तुनिष्ठा अत्यन्ताभावप्रतियोगित्वं पूर्वपक्षी किं पृच्छति अंशित्वरूपेण हेतुना एतत् तन्तु समवेतत्वमेव सिद्ध्येत् इति पृच्छति किम् एतत् तन्तु समवेतत्वं नाम एतत् तन्तुनिष्ठा अत्यन्ताभावप्रतियोगित्व अभावरूपं वा साध्याभावसाधको हेतुः खलु विरोधः विरुद्धः तर्हि साध्याभावसाधकत्वं नोक्तं भवता साध्यं भवति एतत् तन्तुनिष्ठा अत्यन्ताभावप्रतियोगित्वं तस्य साध्यस्य अभावो भवति वा एतत् तन्तु समवेतत्वं नाम नास्ति सः अन्यः पदार्थः तर्हि साध्याभावसाधकत्वं नास्ति कथं तर्हि विरुद्धो हेतुः इत्युच्यते इति शङ्का नव्यैरन्यद् लक्षणम् उक्तं विरोधस्य साध्य असमानाधिकरणो हेतुर्विरुद्धः इति इत्यपि अस्ति साध्य असमानाधिकरणो हेतुर्विरुद्धः तद्दृष्ट्यापि अत्र वक्तुं न शक्यते यतः साध्य सामानाधिकरण्यं दृश्यते क्वचित् पटान्तरे अंशित्वमस्ति एतत् तन्तुनिष्ठा अत्यन्ताभावप्रतियोगित्वमपि अस्ति तर्हि एतत् तन्तुनिष्ठा अत्यन्ताभावप्रतियोगित्वस्य अंशित्वस्य च सामानाधिकरण्यमेव अस्ति तर्हि साध्य असमानाधिकरणो हेतुः विरुद्धः इति तदपि विरुद्धलक्षणम् अत्र न आयाति कथं तर्हि विरोधः हेत्वाभासः इत्युच्यते इति प्रष्टव्यम् तदा वक्तव्यम् अयं प्राचीनानां रीतिः एवं वर्तते साध्यविशेषविरोधः इति साध्यविशेषविरुद्धो हेतुः साध्यसामान्यविरोधी साध्यविशेषविरोधी इत्येवं तत्र अवान्तरविभागाः क्रियन्ते कः आशयः इत्युक्ते यादृशं साध्यं विवक्षितं तत् विरुद्धं किञ्चित् सिद्ध्यति इत्युक्ते तत् साध्यं यथा न सिद्ध्येत् तादृशं किञ्चित् सिद्ध्यति पक्षे यदा साध्यते यद्यपि दृष्टान्ते एतत् तन्तुनिष्ठा अत्यन्ताभावप्रतियोगित्वस्य एतत् तन्तु अंशित्वस्य च पटान्तरे सामानाधिकरण्यमेव दृष्टं परन्तु अन्यत्र असमवेतस्य अस्य पटस्य अंशित्वम् एतत् तन्तुषु समवेतत्वं विना न सिद्ध्यति इति कृत्वा एतत् तन्तु समवेतत्वम् आदाय साध्यं पर्यवस्यति एवञ्च एतत् तन्तु समवेतत्वं यदि अस्ति तर्हि एतत् तन्तुनिष्ठा अत्यन्ताभावप्रतियोगित्वं तत्र न भवति इति केनचित् रूपेण विरोधो वक्तुं शक्यते साध्यविशेषविरोधी इति उच्यते यद्यपि साक्षात् विरोधः अत्र नास्ति तत्र समाधानं वक्तव्यं समाधानं किम् इत्युक्ते अत्यन्तं सरलम् एतत् तन्तु समवेतत्वम् अस्ति इति कृत्वा एतत् तन्तु समवेतत्वं यदि भवति तर्हि एतत् तन्तुनिष्ठा अत्यन्ताभावप्रतियोगित्वं न भवति चेदेव खलु अन्ततो गत्वा भवता साध्यविशेषविरोधोऽपि तदा एव वक्तुं शक्यते तन्नास्ति यतोहि एतत् तन्तु समवेतत्वम् अहम् अङ्गीकरोमि एतत् तन्तु समवेतत्वम् अङ्गीकृत्यैव एतत् तन्तुनिष्ठा अत्यन्ताभावप्रतियोगित्वं मया साध्यते तत् कथम् इत्युक्ते एतत् तन्तु समवेतत्वं प्रति यत् प्रयोजकं तदस्ति एतत् तन्तु समवेतत्वं प्रति एतत् पटस्य एतत् तन्तु समवेतत्वं प्रति किं प्रयोजकम् इत्युक्ते एतत् तन्तुनिष्ठ प्रागभावप्रतियोगित्वं यः पदार्थः एतत् तन्तुनिष्ठ प्रागभावप्रतियोगी सः एतत् तन्तु समवेतः इति खलु व्याप्तिरस्ति
तथा च एतत् तन्तुनिष्ठ प्रागभाव प्रतियोगित्वं यद्यस्ति तर्हि एतत् तन्तु समवेतत्वं भवतु, तदप्यस्तु, अत्यन्ताभावोऽप्यस्तु इति। एवं रीत्या अस्माकं मिथ्यात्वानुमानं प्रवृत्तमस्ति। तथा च मिथ्यात्वलक्षणघटकः घटकः यः अत्यन्ताभावः सः एतत् तन्तु समवेतत्वेन विरोधी नास्ति। एतत् तन्तु समवेतत्वमस्तु, अत्र उपादान उपादेय भावो नास्ति इति वक्तुम् अद्वैती न आगतः। तन्तुपटयोः उपादान उपादेय भावो नास्ति इति मिथ्यात्ववादिनाम् आशयो न, किन्तु अन्ये एव आशयः। अतः अस्मदभिमतम् अत्यन्ताभावप्रतियोगित्वं सिद्ध्यत् एतत् तन्तु समवेतत्वं न वारयति, अथवा एतत् तन्तु समवेतत्वं सिद्ध्यत् एतत् तन्तुनिष्ठ अत्यन्ताभावप्रतियोगित्वं न वारयितुं प्रभवति। अतः विरोधो नास्ति इति समाधानं उच्यते। एतत् तन्तुनिष्ठात्यन्ताभावप्रतियोगित्वेऽप्येतत् तन्तु समवेतत्वस्य सत्त्वेन अंशित्वस्य साध्येन विरोधात् इति इदमेव उक्तम्। एतत् तन्तुनिष्ठात्यन्ताभावप्रतियोगित्वेऽपि एतत् तन्तु समवेतत्वम् अस्ति, तस्य सत्त्वेन साध्येन अविरोधात्। कुतः इत्युक्ते एतत् निष्ठ अत्यन्ताभावप्रतियोगित्वं हि एतत् समवेतत्वे प्रयोजकं न भवति। तयोः प्रयोज्य प्रयोजकभावः अस्ति चेदेव खलु इदं वक्तव्यम्। एतत् तन्तुनिष्ठ अत्यन्ताभाव अप्रतियोगित्वं मया अन्यथा पठितम्। एतत् तन्तुनिष्ठ अत्यन्ताभाव अप्रतियोगित्वम् एतत् तन्तु समवेतत्वं प्रति प्रयोजकं वा नास्ति। एतत् तन्तुनिष्ठ प्रागभावप्रतियोगित्वम् एतत् तन्तु समवेतत्वं प्रति प्रयोजकम् इति वक्तव्यम्। इदं पूर्वमपि चतुर्थमिथ्यात्वलक्षणे निरूपितम्, पुनः विस्तरो नापेक्ष्यते। एतत् तन्तुनिष्ठात्यन्ताभाव अप्रतियोगित्वं हि एतत् तन्तु समवेतत्वे प्रयोजकं न भवति। कुतः? यदि प्रयोजकं स्यात् तर्हि एतत् तन्तुनिष्ठ अत्यन्ताभाव अप्रतियोगित्वे सति एतत् तन्तु समवेतत्वं स्यात्, परन्तु तथा नास्ति। परमते केवलान्वयी धर्ममात्रस्य एतत् समवेतत्व आपत्तेः ये केवलान्वयी धर्माः तद् अत्यन्ताभावः सर्वत्र भवन्ति इति कृत्वा एतत् तन्तुनिष्ठ अत्यन्ताभावप्रतियोगित्वम् आकाशे अस्ति। आकाशाभावः सर्वत्र अस्ति न वा? तर्हि आकाशस्य एतत् तन्तुनिष्ठः या अत्यन्ताभावः आकाशाभावः तत् प्रतियोगित्वम् आकाशे अस्ति। केवलान्वयी धर्मः केवलान्वयी धर्ममात्रस्य केवलान्वयी धर्ममात्रस्य इत्युक्तं। केवलान्वयी धर्ममात्रस्य सर्वत्र विद्यमानत्वेन एतत् समवेतत्वापत्तेः इत्युक्ते एतत् तन्तुनिष्ठा अत्यन्त अभाव अप्रतियोगित्वम् अस्ति। केवलान्वयी धर्ममात्रस्य एवं वक्तव्यं। केवलान्वयी धर्माः इत्यस्य कोऽर्थः? सर्वत्र विद्यमानाः धर्माः। तर्हि एतत् तन्तुष्वपि ते धर्माः वर्तन्ते। तर्हि एतत् तन्तुनिष्ठा अत्यन्ताभाव अप्रतियोगित्वं केवलान्वयी धर्मे अस्ति। मया पूर्वं किञ्चित् अश्रद्धया उक्तम् इति भाति। एतत् तन्तुनिष्ठ अत्यन्ताभाव अप्रतियोगित्वं केवलान्वयी धर्मेषु सर्वत्र वर्तते। प्रमेयत्वं, वाच्यत्वं, मेयत्वम्, आकाशात्यन्ताभावः इत्यादिषु सर्वेषु पदार्थेषु आकाशात्यन्ताभावः केवलान्वयी, तस्य अत्यन्ताभावो न भवति। प्रमेयत्वं केवलान्वयी, तस्य अत्यन्ताभावो न भवति। वाच्यत्वं केवलान्वयी। एतेषां सर्वेषामपि पदार्थानां सर्वत्र विद्यमानत्वेन एतत् तन्तुष्वपि विद्यमानत्वेन एतत् तन्तुनिष्ठ अत्यन्ताभाव अप्रतियोगित्वं केवलान्वयी पदार्थेषु अस्ति, परन्तु एतत् तन्तु समवेतत्वं नास्ति। अतः एतत् तन्तुनिष्ठ अत्यन्ताभाव अप्रतियोगित्वम् एतत् तन्तु समवेतत्वे प्रयोजकम् इति न वक्तव्यम्। किं तर्हि वक्तव्यं? किन्तु एतन्निष्ठ प्रतियोगित्वादिकं प्रागभावप्रतियोगित्वादिकमेव एतत् तन्तु समवेतत्वे प्रयोजकं तत्तु अस्ति। तस्मात् एतत् तन्तु समवेतत्वमपि अस्ति अस्य पटस्य। एतत् तन्तुनिष्ठ अत्यन्ताभाव प्रतियोगित्वमपि अस्ति इति समर्थ्यते। अत्र एतन्निष्ठ प्रागभावप्रतियोगित्वादिकम् इति किमर्थम् उक्तम् इत्युक्ते वस्तुगत्या एतत् तन्तु समवेतत्वम् इत्यस्य एतत् तन्तूपादानकत्वम् इत्यर्थः। पटः एतत् तन्तु समवेतः इत्युक्ते एतत् तन्तूपादानकः। तत्र किं प्रयोजकं?
एतत्तन्तुनिष्ठ प्रागभावप्रतियोगित्वम् इति कथनं नैयायिकरीत्या नैयायिकमर्यादाम् अनुसृत्य सत्कार्यवादिनस्तु तथा न वदन्ति। सत्कार्यवादिनस्तु उत्पत्तेः पूर्वं तस्य अभावं नाङ्गीकुर्वन्ति। उत्पत्तेः पूर्वमपि कारणतादात्म्येन सत्त्वात्। अतः सत्कार्यवादरीत्या उपादानत्वे किं प्रयोजकम् इति वक्तव्यं। तदा किं वक्तव्यम्? उपादाने उपादानतादात्म्यं प्रयोजकमिति। उत्पत्तेः पूर्वम् अभिव्यक्तेः पूर्वं यद् उपादानतादात्म्यं तदेव तत्र समवेतत्वमिति न उपादेय भावे प्रयोजकम्। तथा च मृदि तादात्म्येन पटो नास्ति, तस्मात् कारकव्यापारेणापि मृत्सकाशात् पटो नोत्पद्यते। तन्तुषु तादात्म्येन घटो नास्ति, अत एव तत्र कारकव्यापारे कृतेपि तन्तुभ्यः घटो न अभिव्यज्यते। एवञ्च यत्र यत् तादात्म्येन सूक्ष्मरूपेण अस्ति तत्र तस्य उपादेयम्, यत्र अस्ति तदुपादानम् इति तत्र उपादान उपादेय भावे नियामकम् इति सत्कार्यवादिनाम् अभिप्रायेण वक्तव्यम्। अतः तत् संग्रहाय आदिपदं निक्षिप्तम् इति ज्ञातव्यम्। एतन्निष्ठ प्रागभावप्रतियोगित्व आदिकम् इति। तच्च एतन्निष्ठात्यन्ताभावप्रतियोगित्वेपि न विरुद्धम् इति उपपादितम् अधस्तात्। पूर्वमेव अधस्तात् इत्युक्ते चतुर्थमिथ्यात्वप्रकरणे। द्वितीय मिथ्यात्वप्रकरणेपि उक्तं। कथमुक्तं? विषमसत्ताकयोर्विरोधो नास्ति इत्यभिप्रायेण अत्यन्ताभावः पारमार्थिकः इति पक्षे विरोधो नास्ति। अतः एकया रीत्या वा अन्यया रीत्या वा तत् परिहर्तुं शक्यते। एतत् समवेतत्वञ्च एतदुपादानकत्वं न तु नित्यसम्बन्धशालित्वं तस्य अनभ्युपगमात्। एतत्तन्तु समवेतत्वं समवेतत्वम् इति भवता उच्यते। किं समवायसम्बन्धः अङ्गीक्रियते वा वेदान्तिना? इत्युक्ते नाङ्गीक्रियते। समवायाभ्युपगमाच्च साम्याद् अनवस्थितेः इति सूत्रकारेणैव साक्षात् समवायसम्बन्धः निरस्तः। तर्हि समवायसम्बन्धः न अङ्गीक्रियते, तर्हि समवेतम् इति कथं व्यवहारः इति चेत् तत्सर्वं परकीयभाषया उक्तं तावदेव, स्वकीय अभिप्रायेण न। अतः उच्यते एतत् समवेतत्वञ्च एतदुपादानकत्वं तत्रैव तात्पर्यं, न तु समवायसम्बन्धेन विद्यमानत्वम् इत्यत्र तात्पर्यं नास्ति। कुतः? नित्यसम्बन्धानङ्गीकारात्। अतः नित्यसम्बन्धशालित्वं न, नित्यसम्बन्धसमवायः। नित्यः कोऽपि सम्बन्धो नाङ्गीक्रियते, अतः नित्यसम्बन्धशालित्वं न समवेतत्वं तस्यानभ्युपगमात्। एवञ्च समवायत्वेन रूपेण समवायः अत्र न प्रवेशितः इति तात्पर्यम् इति। एतावत्पर्यन्तम् अनेके हेत्वाभासाः पृष्टाः समाहिताश्च। इतः परं विशिष्य विचारः आरभ्यते। तत्रैव किञ्चित् युष्माकम् एकाग्रता अपेक्षते, अन्यथा किम् उच्यते इति बोधो न भवति। विलिख्य द्रष्टव्यम्। ये एकवारं श्रुत्वा नावगच्छन्ति तैः अनेकवारं श्रुत्वा तद् विलिख्य यदा दृश्यते तदा शनैः अवगन्तुं शक्यते। किञ्चित् काठिन्यमस्ति। काठिन्यम् इत्युक्ते अन्यत् किमपि न, एकाग्रता अपेक्षते इति तावदेव। शब्दाः अनेके आगच्छन्ति, ततः श्रद्धया पठनीयम् इति। किं क्रियते? कश्चन अनुमानप्रयोगः प्रदर्श्यते पूर्वपक्षिणा। सिद्धान्तिनाम् अनुमानं किमस्ति? अयं पटः एतत्तन्तुनिष्ठा अत्यन्ताभावप्रतियोगी अंशित्वात् पटान्तरवत्। अस्य सत्प्रतिपक्षानुमानं किं भविष्यति? अयं पटः एतत्तन्तुनिष्ठा अत्यन्ताभावप्रतियोगी न। कश्चन हेतुः अपेक्षते। एतत्तन्तु आरब्धत्वात् व्यतिरेकेण पटान्तरवत् इति प्रतिरोधः इति। व्यतिरेकानुमानं, प्रतिरोधो नाम सत्प्रतिपक्षः। प्रतिरोधः क्रियते इत्युक्ते सत्प्रतिपक्षानुमानं प्रयुज्यते इत्यर्थः। अयं पटः एतत्तन्तुनिष्ठा अत्यन्ताभावप्रतियोगी न, एतत्तन्तुआरब्धत्वात्
व्यतिरेकेण पटान्तरवत् इति उच्यते। अत्र एतत्तन्तुनिष्ठा अत्यन्ताभाव प्रतियोगित्व अभावः साध्यः। इदानीं पूर्वपक्षिणां सत्प्रतिपक्षानुमानस्य उपरि एकः प्रश्नः क्रियते, इदं साध्यम् अप्रसिद्धम् इति। भवता यत् साध्यं निर्दिश्यते तद् अप्रसिद्धम् इति शङ्का क्रियते। न च अप्रसिद्धविशेषणत्वं, विशेषणं नाम साध्यं, पक्षे साध्यं विशेषणं भवति, पक्षः विशेष्यो भवति, अतः अप्रसिद्धविशेषणत्वम् इति प्राचीनैः शब्दप्रयोगः क्रियते, साध्या प्रसिद्धिः इत्यर्थः। इदं साध्यम् अप्रसिद्धं किं? पूर्वपक्षिणां सत्प्रतिपक्षानुमाने यत् साध्यं तद् अप्रसिद्धमिति। किं तत्? एतत्तन्तुनिष्ठात्यन्ताभाव अप्रतियोगित्वाभावः इत्युक्ते कोऽर्थः? एतत्तन्तुनिष्ठात्यन्ताभाव प्रतियोगित्वम् इत्यर्थः। एतत्तन्तुनिष्ठात्यन्ताभाव, पश्यतु, अयं पटः एतत्तन्तुनिष्ठात्यन्ताभाव प्रतियोगी न इति उच्यते। तर्हि एतत्तन्तुनिष्ठात्यन्ताभाव प्रतियोगी न इत्युक्ते कोऽर्थः? एतत्तन्तुनिष्ठात्यन्ताभाव प्रतियोगित्वाभावः इति वक्तव्यं खलु। तत्र साध्यप्रसिद्धिः कथं वक्तव्या? पक्षाद् अन्यत्र वक्तव्यं। पक्षे साध्यप्रसिद्धिः इति न वक्तव्यं, पक्षाद् अन्यत्र साध्यस्य प्रसिद्धिः वक्तव्या। तत् कुत्रापि वक्तुं न शक्यते इति। एतत्तन्तुनिष्ठा अत्यन्ताभाव प्रतियोगित्वाभावः खलु पूर्वपक्षिणः साध्यं भवति। श्रद्धया श्रोतव्यम्। एतत्तन्तुनिष्ठा अत्यन्ताभाव प्रतियोगित्वाभावः पूर्वपक्षिणः साध्यं भवति। एतत् पक्षे पक्षात् भिन्ने कुत्रापि नास्ति। एतत्तन्तुनिष्ठा अत्यन्ताभाव प्रतियोगित्वाभावः पक्षात् भिन्ने कुत्रापि नास्ति। पक्षे अस्ति वा इत्युक्ते पक्षे तु संदिग्धं। पक्षे एतत्तन्तुनिष्ठत्वेन यद्यत् प्रतीयते तस्य सर्वस्यापि पक्षसमत्वं खलु। एतत्तन्तुषु संयोगेन वा समवायेन वा यद्यत् सम्बद्धमस्ति तस्य सर्वस्यापि अत्यन्ताभाव प्रतियोगित्वं साधयितुम् आगतः भवति सिद्धान्ति। एवञ्च सिद्धान्ति यदा एवम् अनुमानं प्रयुङ्क्ते तर्हि एतत्तन्तुषु विद्यमानत्वेन यत्किञ्चित् प्रतीयते तत्र सर्वत्रापि तत् अत्यन्ताभाव प्रतियोगी न वा इति साध्यसन्देहः एव अस्ति। यतोहि मया उक्तम् एतत्तन्तु समवेतस्य पटस्य विषये एव इदम् अनुमानमिति न, किन्तु पक्षतावच्छेदकाक्रान्ताः सर्वेपि एतत्तन्तु सम्बद्धतया यद्यत् प्रतीयते, एतत्तन्तुषु विद्यते इति वा विद्यमानत्वेन यद्यत् प्रतीयते सर्वस्यापि अत्यन्ताभावं साधयितुं सिद्धान्तिना अनुमानप्रयोगः क्रियमाणः अस्ति। तर्हि एतत्तन्तुषु सम्बद्धत्वेन यत् प्रतीयते तस्य सर्वस्यापि अत्यन्ताभावप्रतियोगित्व तदभावाभ्यां सन्देहः एव अस्ति, न तु अत्यन्ताभावप्रतियोगित्व अभावनिश्चयः। तस्मात् अस्य साध्यस्य निश्चयस्तु पक्षे वक्तुं न शक्यते, पक्षातिरिक्तेपि वक्तुं न शक्यते इति कृत्वा साध्या प्रसिद्धिः इति प्रश्नः। तत्र साध्या प्रसिद्धिं वारयितुम् एकम् अनुमानम् अन्यत् प्रयुज्यते। तत्रापि केचन विशेषाः भवन्ति। एतत् निष्ठ अत्यन्ताभाव प्रतियोगित्वं किञ्चिन्निष्ठ अत्यन्ताभाव प्रतियोगी संसर्गाभाव प्रतियोगित्व व्याप्यत्वात् इति इदम् अनुमानं द्रष्टव्यम्। इदानीम् अन्यत् सर्वं त्यज्यतां, केवलं पूर्वपक्षिणा एकं सत्प्रतिपक्षानुमानं कृतं, तत्रत्य साध्यम् अप्रसिद्धम् इति उक्तम्। अप्रसिद्धिं वारयितुं सः साध्यप्रसिद्ध्यर्थं स्वकीयसाध्यप्रसिद्ध्यर्थम् अन्यदेकम् अनुमानं प्रयुङ्क्ते, तदेव अनुमानम् इदानीम् उच्यते। किम् अनुमानम्? एतन्निष्ठ अत्यन्ताभाव प्रतियोगित्वं किञ्चिन्निष्ठ अत्यन्ताभाव प्रतियोगी संसर्गाभाव प्रतियोगित्व व्याप्यत्वात् प्रागभाव प्रतियोगित्ववत् इति। हेतुं दृष्टान्तं च त्यजतु। प्रथमतः पक्षं साध्यं च पश्यतु। कथमासीत् पूर्वपक्षिणः अनुमानम्? अयं पटः एतत् तन्तुनिष्ठात्यन्ताभाव प्रतियोगी न इति आसीत्।
तर्हि एतत्तन्तुनिष्ठात्यन्ताभावप्रतियोगित्वाभावः साध्यं। तर्हि एतत्तन्तुनिष्ठात्यन्ताभावप्रतियोगित्वाभावं प्रसिद्धं कर्तुं किं कर्तव्यम्? एतत्तन्तुनिष्ठात्यन्ताभावप्रतियोगित्वं किञ्चित् निष्ठात्यन्ताभावप्रतियोगी इति। एतत्तन्तुनिष्ठात्यन्ताभावप्रतियोगित्वम् इत्ययं धर्मः कुत्रचित् नास्ति। कुत्र इति न, कुत्रचित् नास्ति इत्येवं रूपेण अनुमानं निर्दिश्यते। तर्हि अनेन अनुमानेन किं भविष्यति? एतत्तन्तुनिष्ठात्यन्ताभावप्रतियोगित्वस्य अत्यन्ताभावः कुत्रचित् सिद्ध्यति, तर्हि तदीयं साध्यं सिद्ध्यति इति आशयेन अनुमानं प्रयुङ्क्ते। तत्र एवञ्च पक्षसाध्यं च ज्ञातं। तत्र हेतौ विशेषः। हेतुः कः प्रयुक्तः? संसर्गाभावप्रतियोगित्वव्याप्यत्वं। संसर्गाभावप्रतियोगित्वव्याप्यत्वात् प्रागभावप्रतियोगित्ववत् इति। इदानीं तत्र अस्मिन् अनुमाने नाम साध्यप्रसिद्ध्यर्थं कृते अनुमाने कथं व्याप्तिः इति पश्यामः। यत्र यत्र संसर्गाभावप्रतियोगित्वव्याप्यत्वं तत्र तत्र किञ्चित् निष्ठात्यन्ताभावप्रतियोगित्वम् इति। किञ्चित् निष्ठात्यन्ताभावप्रतियोगित्वं साध्यं कृतमस्ति। तर्हि यत्र यत्र संसर्गाभावप्रतियोगित्वव्याप्यत्वं तत्र तत्र किञ्चित् निष्ठात्यन्ताभावप्रतियोगित्वम् इत्यस्ति। अत्र किञ्चित् काठिन्यं किम् इत्युक्ते हेतौ एकं व्याप्यत्वं प्रविष्टमस्ति। हेतुः स्वयं व्याप्यः, साध्यस्य व्याप्यो भवति हेतुः, व्याप्यत्वघटितः हेतुः। हेतुस्वरूपे एव एकं व्याप्यत्वं घटकीकृतमस्ति। तथा च किं भवति? तद्व्याप्यत्वं प्रथमतः परीक्षणीयं। तत्रैव हेतुस्वरूपे एव एकः व्याप्यव्यापकभावः प्रविष्टः, संसर्गाभावप्रतियोगित्वव्याप्यत्वम् इति। कस्मिन् दृष्टान्ते समर्थनीयं? प्रागभावप्रतियोगित्वे इदं द्वयमस्ति इति वक्तव्यं। प्रागभावप्रतियोगित्वे संसर्गाभावप्रतियोगित्वव्याप्यत्वमस्ति, किञ्चित् निष्ठात्यन्ताभावप्रतियोगित्वं च अस्ति इति समन्वयः कर्तव्यः। ततः पूर्वं संसर्गाभावप्रतियोगित्वव्याप्यत्वम् इत्यस्य कोऽर्थः इति द्रष्टव्यं। यत्र यत्र संसर्गाभावप्रतियोगित्वव्याप्यत्वं तत्र तत्र किञ्चित् निष्ठात्यन्ताभावप्रतियोगित्वम् इति अस्ति। संसर्गाभावप्रतियोगित्वव्याप्यत्वम् अस्य कोऽर्थः? इदानीं प्रागभावप्रतियोगित्वे एव समन्वयं कुर्मः। प्रागभावप्रतियोगित्वे व्याप्यमस्ति, व्यापकं च अस्ति इति वक्तव्यं खलु। प्रागभावप्रतियोगित्वं दृष्टान्तः। प्रागभावप्रतियोगित्वे व्याप्यं च अस्ति, व्यापकं च अस्ति इति वक्तव्यं। प्रकृते व्याप्यं किं? संसर्गाभावप्रतियोगित्वव्याप्यत्वं व्याप्यं। तर्हि प्रागभावप्रतियोगित्वे संसर्गाभावप्रतियोगित्वव्याप्यत्वमस्ति इति वक्तव्यं प्रथमतः। तदा दृष्टान्ते हेतोः समन्वयो जातः इति वक्तुं शक्यते। तत् परीक्षां कुर्मः। तत्र प्रागभावप्रतियोगित्वे संसर्गाभावप्रतियोगित्वव्याप्यत्वमस्ति इत्यस्य कोऽर्थः? यत्र यत्र प्रागभावप्रतियोगित्वं तत्र तत्र संसर्गाभावप्रतियोगित्वम् इत्येका व्याप्तिरस्ति इत्यर्थः। एवं खलु? प्रागभावप्रतियोगित्वे संसर्गाभावप्रतियोगित्वव्याप्यत्वमस्ति इत्यस्य कः अर्थो भवति? यत्र यत्र प्रागभावप्रतियोगित्वं तत्र तत्र संसर्गाभावप्रतियोगित्वम् इति काचन व्याप्तिरस्ति इति। इयं व्याप्तिः किमन्तर्भावेण वक्तव्या? यत्किञ्चित् घटाद्यन्तर्भावेण वक्तुं शक्यते। घटे प्रागभावप्रतियोगित्वमस्ति, संसर्गाभावप्रतियोगित्वं च अस्ति। संसर्गाभावो नाम कः? संसर्गाभाव इति प्रागभाव प्रध्वंसाभाव प्रागभाव प्रध्वंसाभाव अत्यन्ताभावानां त्रयाणां संज्ञा तावदेव। तर्हि घटे प्रागभावप्रतियोगित्वमस्ति, संसर्गाभावप्रतियोगित्वं च अस्ति इति कृत्वा संसर्गाभावप्रतियोगित्वव्याप्यत्वरूपं व्याप्यं प्रागभावप्रतियोगित्वे अस्ति। आगतं वा? इदानीं व्यापकमस्ति इति वक्तव्यं। व्यापकं किं? किञ्चिन् निष्ठा अत्यन्ताभावप्रतियोगित्वं व्यापकं, किञ्चिन् निष्ठा अत्यन्ताभावप्रतियोगित्वं प्रागभावप्रतियोगित्वे अस्ति इति वक्तव्यम्। इत्यस्य कोऽर्थः? प्रागभावप्रतियोगित्वं कुत्रचित् नास्ति। प्रागभावप्रतियोगित्वं यत्र नास्ति तत्र यदि कुत्रचित् नास्ति तर्हि किञ्चिन् निष्ठा अत्यन्ताभावप्रतियोगित्वं प्रागभावप्रतियोगित्वे आगच्छति। तत् कथम् इत्युक्ते पश्यतु, आकाशः, आकाशो नोत्पद्यते इति रीत्या नैयायिकानां मते आकाशो नोत्पद्यते। तर्हि आकाशे अथवा आत्मनि
किञ्चिन्निष्ठः यः अत्यन्ताभावः, आत्मनिष्ठः यः अत्यन्ताभावः, प्रागभावप्रतियोगित्व अत्यन्ताभावः। तत् प्रतियोगित्वं प्रागभावप्रतियोगित्वे अस्ति। आत्मनि प्रागभावप्रतियोगित्वम् अस्ति वा? नास्ति। आकाशे प्रागभावप्रतियोगित्वम् अस्ति वा? नास्ति। तर्हि आत्मनि वा आकाशे वा विद्यमानः यः अत्यन्ताभावः इत्युक्ते प्रागभावप्रतियोगित्व अत्यन्ताभावः। तादृश अत्यन्ताभावप्रतियोगित्वं प्रागभावप्रतियोगित्वे आगतम्। एवञ्च किञ्चिन्निष्ठ आकाशादिनिष्ठ अत्यन्ताभावप्रतियोगित्वं प्रागभावप्रतियोगित्वे अस्ति इति रीत्या प्रागभावप्रतियोगित्वरूपदृष्टान्ते संसर्गाभावप्रतियोगित्वव्याप्यत्वरूपं व्याप्यं प्रकृतानुमानव्याप्यं हेतुः, किञ्चिन्निष्ठात्यन्ताभावप्रतियोगित्वरूपं व्यापकं प्रकृतानुमानसाध्यं द्वयमपि आगतं समन्वितम् इति कृत्वा दृष्टान्ते हेतुसाध्ययोः समन्वयः साध्यप्रसिद्ध्यर्थं कृतस्य अनुमानस्य हेतुसाध्ययोः समन्वयः जातः इति। इदानीं ग्रन्थं पश्यामः। न च अप्रसिद्धविशेषणत्वम् एतन्निष्ठात्यन्ताभावप्रतियोगित्वं किञ्चिन्निष्ठात्यन्ताभावप्रतियोगी संसर्गाभावप्रतियोगित्वव्याप्यत्वात् प्रागभावप्रतियोगित्ववत् इति सामान्यतस्तत्प्रसिद्धेः। इतः परं न च आकाशात्यन्ताभावमादाय घटादौ संसर्गाभावप्रतियोगित्वव्याप्यत्वग्रहात् तस्य च केवलान्वयित्वेन किञ्चिन्निष्ठात्यन्ताभावप्रतियोगित्वाभावात् तत्र व्यभिचार इति वाच्यम्। एका व्यभिचारशङ्का क्रियते। कथं क्रियते इत्युक्ते आकाशाभावः केवलान्वयी, सः यत्र यत्र अस्ति घटादौ अस्ति तत्र संसर्गाभावप्रतियोगित्वम् अस्ति, घटे संसर्गाभावप्रतियोगित्वम् अस्ति। तर्हि आकाशाभावः यत्र तत्र संसर्गाभावप्रतियोगित्वम् इति वक्तुं शक्यते। घटे आकाशाभावः अस्ति, तत्र संसर्गाभावप्रतियोगित्वं च अस्ति। तर्हि संसर्गाभावप्रतियोगित्वव्याप्यत्वम् आकाशात्यन्ताभावे अस्ति। संसर्गाभावप्रतियोगित्वव्याप्यत्वम् आकाशात्यन्ताभावे अस्ति इत्यस्य कोऽर्थः? यत्र यत्र आकाशात्यन्ताभावः अस्ति घटादौ तत्र संसर्गाभावप्रतियोगित्वम् अस्ति इति। तर्हि संसर्गाभावप्रतियोगित्वव्याप्यत्वरूपो यो हेतुः सः कुत्र अस्ति? आकाशात्यन्ताभावे अस्ति। परन्तु किञ्चिन्निष्ठ अत्यन्ताभावप्रतियोगित्वम् आकाशात्यन्ताभावे अस्ति वा? नास्ति। एवञ्च संसर्गाभावप्रतियोगित्वव्याप्यत्वरूपो हेतुः आकाशात्यन्ताभावे आगतः, परन्तु आकाशात्यन्ताभावस्य अत्यन्ताभावो नास्ति इति कृत्वा किञ्चिन्निष्ठ अत्यन्ताभावप्रतियोगित्वरूपं साध्यम् आकाशात्यन्ताभावे नास्ति। अतः आकाशात्यन्ताभावम् अत्यन्ताभावान्तर्भावेण व्यभिचारो भवति इति शङ्का। अस्याः शङ्कायाः समाधानम् एवं न वक्तुं शक्यते। व्याप्यमस्ति व्यापकं नास्ति चेदेव खलु व्यभिचारः। व्याप्यमस्ति व्यापकं नास्ति चेदेव खलु व्यभिचारः। व्यापकं साध्यं, साध्याभाववति हेतुसत्त्वे व्यभिचारः। तर्हि व्याप्यमस्ति व्यापकं नास्ति, तर्हि व्यभिचारः इति वक्तव्यम्। परन्तु व्याप्यमस्ति इति वक्तुं न शक्यते। आकाशात्यन्ताभावे व्याप्यं नास्ति। व्याप्यं किं? संसर्गाभावप्रतियोगित्वव्याप्यत्वं व्याप्यं हेतुः। प्रकृतानुमाने हेतुः संसर्गाभावप्रतियोगित्वव्याप्यत्वं। संसर्गाभावप्रतियोगित्वव्याप्यत्वम् आकाशात्यन्ताभावे अस्ति वा इति किञ्चित् परीक्ष्यताम्। तदा ज्ञायते नास्ति इति। भवता किञ्चित् एकं स्थलं प्रदर्श्य व्याप्यत्वम् उक्तं, परन्तु व्याप्यत्वं नास्ति, केवलं सामानाधिकरण्यमेव अस्ति। पुनः पश्यामः। संसर्गाभावप्रतियोगित्वव्याप्यत्वम् आकाशात्यन्ताभावे अस्ति इति भवता उक्तं खलु। कथम् उक्तं? यत्र यत्र आकाशात्यन्ताभावः तत्र संसर्गाभावः इति वक्तव्यं। यत्र यत्र आकाशात्यन्ताभावः तत्र तत्र संसर्गाभावप्रतियोगित्वम् इति वक्तव्यं। भवता कथम् उक्तं? यत्र यत्र आकाशात्यन्ताभावः घटे तत्र संसर्गाभावप्रतियोगित्वम् इत्युक्तं। तावता किम्?
एकत्र दृष्टम् इति कृत्वा व्याप्तिर्लभ्यते वा, व्याप्यव्यापकभावो लभ्यते वा, न भवति। यत्र यत्र आकाशात्यन्ताभावः तत्र तत्र संसर्गाभावप्रतियोगित्वम् अपेक्षते, तद् न भवति। कुतः? आकाशात्यन्ताभावस्य केवलान्वयित्वात् आकाशात्यन्ताभावः प्रमेयत्व वाच्यत्वादावपि अस्ति। आकाशात्यन्ताभावः आत्मन्यपि अस्ति, बहुत्र अस्ति, केवलान्वयित्वात्। तत्र सर्वत्र संसर्गाभावप्रतियोगित्वम् अस्ति वा? नास्ति। एवञ्च यत्र यत्र इति निवेशितं, यत्र यत्र अदैव व्याप्यत्वपर्यन्तं संसर्गाभावप्रतियोगित्वं व्याप्यत्वम् इति यदा उच्यते तदा आकाशात्यन्ताभावे व्यभिचारो न भवति। यतः आकाशात्यन्ताभावस्य संसर्गाभावप्रतियोगित्वं व्याप्यत्वं नास्ति। यत्र यत्र आकाशात्यन्ताभावः तत्र तत्र संसर्गाभावप्रतियोगित्वम् इति व्याप्तिर्नास्ति। तस्मात् आकाशात्यन्ताभावान्तर्भावेण व्यभिचारो न वक्तुं शक्यते इति ग्रन्थस्य आशयः। पठामि। न च आकाशात्यन्ताभावस्य घटादौ, घटादौ इत्युक्ते घटाद्यन्तर्भावेण इत्यर्थः, घटाद्यन्तर्भावेण संसर्गाभावप्रतियोगित्व व्याप्यत्वग्रहात्। कुत्रचित् एकत्र गृहीतं व्याप्यत्वग्रहः वस्तुगत्या नास्ति, व्याप्यत्वग्रहो वर्तते इति मत्वा पूर्वपक्षी पृच्छति। न च अत्यन्ताभावस्य घटादौ संसर्गाभावप्रतियोगित्व व्याप्यत्वग्रहात् तस्य च केवलान्वयित्वेन, तस्य इत्युक्ते आकाशात्यन्ताभावस्य केवलान्वयित्वेन किञ्चिन्निष्ठा अत्यन्ताभावप्रतियोगित्वाभावात् आकाशाभावस्य अत्यन्ताभावो वक्तुं न शक्यते इति कृत्वा तत्र व्यभिचारः इति वाच्यम्। समाधानं किं? संसर्गाभावप्रतियोगित्व अनधिकरणे केवलान्वयिनि धर्मे सत्वेन आकाशात्यन्ताभावस्य संसर्गाभावप्रतियोगित्व अव्याप्यत्वेन व्यभिचाराभावात् इति। आकाशाभावे अस्मदीय हेतुरेव नास्ति, हेतुरेव नास्ति। संसर्गाभावप्रतियोगित्व व्याप्यत्वम् अस्मदीयो हेतुः, सः हेतुः आकाशात्यन्ताभावे नास्ति। यतोहि आकाशात्यन्ताभावः संसर्गाभावप्रतियोगित्व अनधिकरणे केवलान्वयिनि धर्मे वर्तते। केवलान्वयि धर्मेषु किमस्ति? किमस्ति? आकाशात्यन्ताभावो वर्तते, परन्तु संसर्गाभावप्रतियोगित्वं नास्ति। अतः संसर्गाभावप्रतियोगित्व व्याप्यत्वरूपो हेतुः आकाशात्यन्ताभावे नास्ति, साध्यमपि नास्ति। साध्यं नास्ति, हेतुरस्ति चेदेव खलु व्यभिचारः। उभयमपि नास्ति, तस्मात् तत्र व्यभिचारो नास्ति। एतावता किं जातम् इत्युक्ते पूर्वपक्षिणां सत्प्रतिपक्षानुमानं स्थितं, खण्डनं न जातं। पूर्वपक्षिणां सत्प्रतिपक्षानुमाने सिद्धान्तिना साध्याप्रसिद्धिः आशंकिता। साध्याप्रसिद्धिवारणाय पूर्वपक्षिणा एव एकम् अनुमानं कृतं। तस्मिन् अनुमाने हेतुसाध्ययोः समन्वयः कृतः, तत्र व्यभिचारो नास्ति इत्युक्तं। तथा च साध्यप्रसिद्ध्यर्थं यदनुमानं तत् सम्यगस्ति इति जातं। तर्हि साध्यं प्रसिद्धं, तस्मात् पूर्वपक्षिणां सत्प्रतिपक्षानुमानम् इदानीं स्थितम् इति चेन्न इत्यारभ्य इतः परं तस्य खण्डनं कर्तव्यमस्ति। खण्डनाय किञ्चित् समयः पुनः अपेक्षते। अद्य तु न समाप्यते, अतः श्वः एव अनुवर्तयिष्यामः। अद्य उपसंह्रियते। श्रीगुरुभ्यो नमः। ओं तत्सत्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते